नमोऽस्तु देवि वाराहि जयैकारस्वरूपिनी जपित्वा भूमिरूपेण नमो भगवतः प्रिये जयक्रोडास्तु वाराहि देवि त्वां च नमाम्यहं वाराही विश्वेशि मुख्यवाराहि ते नमः मुख्यवाराहि वन्दे त्वां अन्दे अन्दिनि ते नमः सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरी नमः नमस्तम्बिनि स्तम्भे त्वां जृम्बे जृम्बिणि ते नमः रुन्दे रुन्दिनि वन्दे त्वां नमो देवी तु मोहिनी स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः बाह्वं स्तम्भकरी वन्दे चित्तस्तम्भिनिते नमः चक्षुस्तम्भि त्वां मुख्यस्तम्भि नमो नमः जगत्स्तम्भि वन्दे त्वां जिह्वास्तम्भनकारिणि स्तम्भनं कुरुशत्रूणां कुरु, शत्रु कुरु मे शत्रुनाशनं शीघ्रं वश्यं च कुरुते योग्ने वाचात्मिके नमः तत् चतुष्टयरूपे त्वां शरणं सर्वदा भजे हुमात्मिके पट्रूपेण जय आजानने शिवे देहि मे सकलान् कामान् वाराही जगदीश्वरी नमस्तुभ्यं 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 नमो नमः किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विदानुवदर्चितायां किं दुष्करं त्वयि सकृत्स्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसाम्